जय श्रीकृष्ण जय गोविंद श्री मुकुंदमाला स्तोत्रम कुंभे पुनर्वसौ जातं केरले चोळपट्टने कौस्तुम्भां सन्धारीसं कुलशेखरमेश्रये घोष्यते यस्य नगरे रङ्गयात्रा दिने दिने तामहं शिरसा वन्दे राजानं कुलशेखरं श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्दः जयतु जयतु देवो देवकी नन्दनोऽयं जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु मेघश्यामलः कोमलाङ्गो जयतु जयतु पृथ्वीभारनाशो मुकुन्दः मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मोऽस्तु भवत्प्रसादात् नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम् रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुं भावे भावे हृदयभवने भावयेयं भवन्तं नास्था धर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरिति शारदारविन्दो चरणौ ते मरणेऽपि चिन्तयामि कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कपवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिबृन्दवन्दितं हरचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचि व्याकुले गाधमार्गे हरिसरसि विगाह्यापीयतेजो जलौघं भवमरुपरिखिन्नः खेदमद्य त्यजामि सरसि जनयने शशङ्खचक्रे मुरभिधिमा विरमस्वच्चित्तरन्तुं सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम् माभिर्मन्धमनो विचिन्त्य बहुधा यामिश्चिरं यातनाः नामेनः प्रभवन्ति पापरिपवः स्वामी ननु श्रीधरः आलस्यं व्यपनीय भक्तसुलभं ध्यायस्व नारायणं लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृक्कळत्रत्राणा भारार्धितानां विषमविषयतो ये मब्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणां भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मघः कातरत्वं सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधिनिषन्ना तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दारावर्ते तनयसहजाग्राहसङ्घकुले च संसाराख्ये महति जलधौमब्जतां न स्त्रिदामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमापास्य नाथाख्यानजातम् आस्मार्षं माधवत्वमपि भुवनपते चेतसा माह्नुवानान् मा भुवं त्वत्सपर्यव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भजं श्रीधरं
पाणिद्वन्द्वं समर्चयाच्युतकथः श्रोत्रद्वयं त्वं शृणु कृष्णं लोकयलोचनद्वयहरिर्गच्छाङ्घ्रियुग्मालयं जिग्रघ्राणमुकुन्दपादतुलसीं मूर्धानमाधोक्षजम् हे लोकाः शृणुतः प्रसूतिमरणव्याधिश्चिकित्सामिमां योगज्ञाः समुदाहरन्ति मुनयो यां यज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयतां तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्यः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदुर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरनुः पयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामहा प्रभृतयः कीटाः समस्तासुराः दृष्टे यत्र स तावको विजयते भूमावधूतावधिः बुद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोर्मोद्गमैः कण्ठेनास्वरगद्गदेन नयनेनोद्गीर्न बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतस्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारिण हे माधव हे रामानुज हे जगत्त्रयगुरो हे पुण्डरीकाक्ष मां हे गोपीजननाथ पालय परं जानामि न त्वां विना भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनचातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः शत्रुच्छेदैकमन्त्रं शकलमुपनिषद्वाक्यसम्पूज्यमन्त्रं संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्वाणमन्त्रं सर्वेश्वर्यैकमन्त्रं व्यसनभुजनसन्तुष्टसन्त्राणमन्त्रं जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम् व्यामोहाप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येन्द्रार्तिकरौषधं त्रिभुवनी सञ्जीवनैकौषधं भक्तात्यन्तहितौषधं भवभयत्प्रध्वंसनैकौषधं श्रेयःप्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यान्वहं मेधश्चेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च जगस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिर्विजयते देवः स नारायणः श्रीमन्नाम्न प्रोच्य नारायणाख्यं केन प्रावुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम् मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्य परिचारक भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ नाथे नः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदं सेवायै मृगयामहे नरमहो मोकावराका वयम्
मदनपरिहरस्थितं मदीये मनसि मुकुन्दपादारविन्दधाम्नि हरनयनकृशानुनाकृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरं तीव सतां फलानि प्रावर्तया प्राञ्जलिरस्मि जिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं स्लधसन्धिजर्जरं किमौषधिः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दारावारकरवरसुता ते तनुजो विरिञ्चिः श्रोता वेदस्तव सुरगणो भृत्या वर्गः प्रसादः मुक्तिर्माय जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतस्त्वयत्योन्ययन्न जाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहं कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहं कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनाम निर्मलं स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्तिप्रियचक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्यं हृत्पद्मपद्मे सततं व्यवस्थितं समाहितानां सतताभयप्रदं ते यान्ति सिद्धिं परमां च वैष्णवीं क्षीरसागरतरङ्गश्रीकरासार तारकितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूतं तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण इति श्रीकुलशेखरप्रणीतं मुकुन्दमाला सम्पूर्णम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे जय श्री कृष्ण जय गोविंद।